ह्रीं मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजराव्याधिपीडितं कर्मबन्धनैः। ॐ मनो ज्योतिर्जुघतामाजस्य बृहस्पतिर्यद्यमिमं तनो त्वरिष्ठं यद्यग्गोसमिमं दधातु। विश्वे देवास इह मारयन्ताम्। ॐ प्रतिष्ठ हृदयाय नमः। ॐ अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासम्म जह्वायुव प्रवयामुज्जिहानाः प्रभानवः स्रतेनाकमच्छ शीर्षे स्वाहा। मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं कविगोसम्राजमतिथिञ्जनानामासन्नापात्रं जनयन्त देवाः शिखायोषट। ॐ मर्माणे भर्मणाचार्यामि सोमस्त्वा राजामृतेनानुस्तम्भ उरोर्भर्यो वरुणस्य कृणुतु जयन्तन्त्वानुदेवमरन्तु कवचाय हुम्। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पातः सम्बाहुभ्यां धमति सम्पतित्रया वा भूमि जनयन् देव एकः नेत्रत्रयावषट। ॐ मानस्तोकेतनये मान आयुषिमानो गोखुमानो अश्वेखुरीकः मानो वीरानुद्रभामिनो वधीरे हैष्मन्तः सदमित्वा हवामहे अस्त्राय फट। हरिः ॐ। ॐ गणानान्त्वा गणपति गु हवामहे प्रियाणन्त्वा प्रियपति गु हवामहे निधीणान्त्वा निधिपति गु हवामहे बसो मम आहमजानि गर्भदमात्मम जासि गर्भदम गायत्री तिष्ठुजगत्यनुष्टुपङ्क्त्या सह बृहत्युष्ण्याः ककुप्सूचिभिः संयन्तुत्वा द्विपदाजाश्चतुःपदा त्रिपदाजाश्च षट्पदाः विछन्दाजाश्च सदाः सूचिभिः संयन्तुत्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारिखः सप्तदैव्याः पूर्वेखां पन्थामनुदृशधीरा अन्वाले भीरे रथ्यो नरस्मिन्। हरिः ॐ। ॐ जज्जाग्रतो दूरमुदैति दैवं तदुषुत्पश्य तथैवैति दूरङ्गमं ज्योतिघं ज्योतिरिकं तन्मे मनः शिवसङ्कल्पमुथु येन कर्माणि यपसो मनिखिनो जज्ञे क्रीण्वन्ति विदथे क्षुधिराः जदपूर्वं जक्षमन्तः प्रजानं तन्मे मनः शिवसङ्कल्पस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरं तरमृतं प्रजासु यस्मान्नरते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत्परिगृहीतमृतेन सर्वं येन यद्यस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् रेचः सामजुग्गुह्य यस्मिन् प्रतिष्ठितार्थना भाव्याराः यस्मिंश्च्युतगुसर्वमोतं प्रजानं तन्मे मनः शिवसङ्कल्पमस्तु। सुखार्थीर्स्वानियोजनमनुख्यान्येन यते बिर्भाजिनैव यत्प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ। ॐ सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपाद शभूमिग्गु सर्वते स्मृत्वात्यतिष्ठसाङ्लम्ब पुरुष एवेदग्गु सर्वं यद्भूतं यस्य उताम्रे तत्त्वस्ये सानो जडन्देनातिरोहति एतावानस्य महिमातो ध्यायांश पुरुषः पादोस्य विश्वाभूतानि त्रिपारिशमृतं दिवि त्रिपादूर्ध्व उदयपुरुषः पादोस्यः भूत् पुनः ततो विक्ष्वं विक्रामशासनानसने अभि ततो विराडयात विराजो अधिपुरुषः स जातोऽत्यरिच्यत पश्चाद्भूमिमथो पुरः तस्माद्यज्ञाः सर्वभूतः सम्भृतं प्रेखराज्यं पशूंसांचक्रे भाव्यानारण्या ग्राम्याचसे तस्माद्यज्ञाः सर्वभूतः ऋचः सामान्य जद्दिरे छन्दाग्घोषे जद्दिरे तस्माद्यदुस्तस्मादजायत तस्माद् स्वा अजायन्त जेकेजो भयार्दः गावो हजिग्निरे तस्मात् तस्मात् जाता अजावयः तञ्जज्ञं बारैः क्षिप्रौक्षं पुरुषं जातमृतः तेन देव अजन्त साध्या रेखश्च चे यत्पुरुषं व्यरदुः कतिराव्यकल्पन्न मुखं किमिशासीत् किं बाहु किमूरूपालोच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः ऊरुतरश्च यद्विषः पद्भ्यागुशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निर्जायत नाभ्या आचिरन्तर्क्ष्यगो शीर्ष्णो समर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकावकल्पन्न तत्पुरुषेण विखारी वा यज्ञमतन्वत वसन्तोऽस्यासीराज्यं ग्रीष्मैद्मः सर्दविः सप्तास्यासन् परिदस्त्रिः सप्तसमितः कृताः देवा यज्ञन्तन्वान अबद्धन् पुरुषं पशुम जद्देन जद्दमयजं तदेव जद्देन जद्दमयजं तदेवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचं च यत्र पूर्वे साध्याः सन्ति देवाः अद्यः संभृतः पृथिवे रसाच्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाभिदद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णन्तमसः प्रसात् तमेव विदित्वाति मृत्युमिति नान्यः पन्था विद्यते यनाय प्रजापतिश्चर्तिगर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमूर्जाय ब्राह्मये ऋचं ब्राह्म्यं जनयन्तो देवा अग्रे तदब्रुवन् यत्स्वैवं ब्राह्मणो विद्यात् तस्य देवा असनोसे श्रीश्च ते लक्ष्मीश्च पत्न्या अहोरात्रे पार्श्वे नक्षत्राणि रूपमस्विन व्यात्तम् इष्णन्दिखाण मुम्मयिखाण सर्वलोकं विखाण। हरिः ॐ। आसुः शिशानो वृषभो न भीमो गणागणः क्षोभणस्य रेखिणां संक्रन्दनो निमिख एकवीरः शतगुसेन अजसाकमिन्द्रः संक्रन्दनेन निमिखेन जिष्णुना जुत्कारेण दुश्चवनेन दृष्णुना तदिन्द्रेण जयत्तत्तथ संयुतो नर इक्वनेन भृणां स इक्वस्तै स निखङ्गे वीर्वाशिषगोस्रठा सयुध इन्द्रगणेन सग्गोश्रेष्ठसोमपाबाहुसर्दुग्रदुना प्रतिता बृहस्पते परिद्यार्थेन रक्षाहं मित्रा अपबाधमानः प्रभञ्जनसेनाः प्रवणो जुदा जयन्यस्माकमिद्यविचार्थानं बलज्ञास्तवीरः प्रवीरः सहस्वान् बाजि सहमान उग्रः अभिवीरो अभिसत्वा सहोजा जैत्रमिन्द्रश्रमातिष्ठ गोवित गोत्रविदं गोविदं वज्रबाहुञ्जयन्तमध्वप्रमृणन्तमुजसा इमग्गुसजाता अनुवीरध्वमिन्द्रगुसखायो अनुसगुरभद्वम् अभिगोत्राणि सहसागाः मानोदय वीरः सतमञ्जुरिन्द्रः दुश्चमनः प्रेतनाखाड्युस्माकगुसेन औत्प्रयुत्सु इन्द्र आसां नेता बृहस्पति दक्षिणाज्ञः पुरोहितो सोमः देवसेनानामभिवञ्जतीनां जयन्तीनां मरुतो जन्त्वब्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुसर्द ब्रह्म महामनसां भुवनसेवानां गोखो देवानां जयतां मुदस्थात् उद्धारिखायम गवन्नायुधनुसुतरां मामकानां मनागुषीम् उद्वेत्रहन्वाजिनां भाजिनान्युदृथानां जयता जन्तु गोखाः अस्माकमिन्द्रः समृतिखुद्वजेखस्माकं जा इखवसा जयन्तु अस्माकं वीरा उत्तरे भवन्तु स्मा उदेव अवताहुः अमिखान्तितं प्रतिलोभयन्ति गृहाणाङ्गान्यप्यपरेः अभिप्रेहि निर्दहर्षशोकैरन्देनां त्रास्तमसाश्चन्ताम् अवशिष्टा परापत सर्व्य ब्रह्मसुगूषिते गच्छामित्रां प्रपल्सोमामिखां कञ्चनशिखः प्रेता जयता नर इन्द्रोवः सर्मज्जच्छुतु उग्रावः सन्तु बाहो नादृख्या यथा सथ असौ जासेनां मरुतः परेखामभ्येति न ओजसः प्रदमाना ताङ्गुहततमथापव्रतेन यथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमाराभिषिका इव तं न इन्द्र बृहस्पतिरदितिः सर्मजच्छतु विश्वाः सर्मजच्छतु मर्माणि ते भ्रमणाचार्यामि सोमस्वा राजामृत्येनानुतम् उरोर्भर्यो भरणस्तु जन्तत्वानुदेवामरन्तु। हरिः ओम। बिभ्राद्बृहप्यवदु संयमद्वायुर्दधद्यपतावविहृतम् पातजूतो जो अभिरक्षितना प्रजाः पुपुखपुरदा विराजते उरुत्यञ्जातवीरसं देवं वहन्ति केतवः दृशविश्वासुर्जम् येना पावकचक्षसा भुरण्यन्तं जनाव अनु त्वं वरुण पश्यसि दैव्यावद्वर्जुः आगतगुरथेन सूर्यतता मध्वाजदिग्गु संजाते तं प्रत्नथायं वेन शत्रं देवानां तं प्रत्नथा अपूर्वधा विश्वथेमथा ज्येष्ठता तिम्बारेः खदग्गु सर्वेदम् प्रतीचीनं वृजनन्दहसे धुनिमासुञ्जयन्तमनुयासु वृदसे अयं वेनश्चोदयत्प्रश्नगर्भा ज्योतिर्जरायुरजसोऽभिमाने इममपागुसङ्गमे सूर्यस्य शिशुनप्रमतिभिरिहन्ति चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वृणशाग्नेः आपराद्या वा पृथिवी अन्तर्क्षिगुसूर्य आत्मा जगतस्तसुखः आन ईडाभिर्पीडसे सुषते विश्वानर सविता देवयतु अपि यथा जुवानमुत्स्थानो विश्वं जगदभिपुते मनीखा जडजकच्च वृत्रहन्नुदगा अभिसूर्ज सर्वान्तरेन्द्रते बसे तारणैर्विश्वदर्शतो ज्योतिक्रदसि सूर्ज विश्वमाभाचिरोचनम् तत्सूर्यशरीवत्वन्तन्महित्वं ज्याकर्तोर्भीततगुसञ्जबार जडेरयुक्तहृतः सदस्ताराद्रात्रिभासस्तनुते सिमस्मै तन्मित्रस्य वरुणशाब्जखे सूर्यो रूपं कृणुते देवरूपथे अनन्तमन्यदृशदशपादः कृष्णमन्यद्धरितः संभरन्ति वन्महाव असि सूर्यबडात्य महाव असि महत्ते सतो महिमापनश्चतिद्धार्य महाव असि बट्सूर्यस्रवसा महाव असि तत्रादेव महाव असि मनहादेवानां सूर्यः पुरोहितो विभुज्योतिरदाबिम्ब श्रायन्त इव सूर्यं विश्वेन्द्रस्य पक्षत वसूनि जाते जनमान ओजसा प्रतिभागणदिदिम अर्यादिवा ऊर्जा सूर्यस्य निर्गसः प्रवृत्ता तन्नो मित्रो वृणो मामहन्तामृतिः सिन्धुः पृथिव्यद्योः आकृष्टेन रजसा वर्तमानो निवेशयन्नमृतमृतं च हिरण्येन श्वेतार्थेनादिवो जाति भुवनानि पश्यन्। हरिः ओम। ओम भुः ओम भुवः ओम स्वः ओम नमस्ते रुद्रमन्यव उतोतैखवे नमः बाहुभ्यामुदते नमः जाते रुद्रशिवा तनूरघोरा पापकाचिने तया न तद्वासं तमया गिरिसन्ताब्जाकषेः यामिखं गिरिशं दस्ते बिभर्षतवे शिवाङ्गीर्त्रतां कृमागोषीः पुरुषं शिवेन भजसात्वा गिरिशाच्छावदामसि यथा नः सर्वं जगरक्ष्मगुसुमनाशत अद्य वोचरधिवक्ता प्रथमो देव्य विकक अहिंस सर्वाञ्जं वयं सर्वाच्च जातु धान्योदराचिः पराशुः असौ जताम्रो अरुण उत बभ्रुः सुमङ्गलः। ये चैलग्गूर्द्राभितो दिक्षुश्रिताः सहस्रसो वैखाग्गुहेडैमहे असौ जोवस्रपति नीलग्रीवो विलोहितः उतैनं गोपा अदृथ्रन्नदृथ्रन्नुदाहर्द सदृष्टो मृडादिनः नमोऽस्तु नीलग्रीवाय सहस्राख्यामि दुःखे अथो ये अस्य सत्त्वानो हन्तेभ्यो करं नमः प्रमुञ्च धन्वनस्त्वमुभोरार्त्योर्जाम्म जाश्चते हस्तैकवः पराता भगवो वप विजयन्दनुः कपर्दिनो विशल्यो बाणवाउत अनेच्छन्नस्य जायक्वा वृक्षन्धिकङ्गतिः जाते हेतिर्मे दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमैक्मय परिभुज परिते धन्वनो हेतिर्स्मान् वृणक्तु विश्वतः अथो ज इक्षुदिस्वारस्मन्निदेहितम् अवतत्य धनुष्वगु सहस्राक्ष शते खुदे निसीर्ज शल्यानां मुखा शिवो न सुमना भव नमस्त आयुधायान तथा दृष्टवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानव महान्तमुतमानो अर्भकं मानव क्षन्तमुतमानुक्षितम मानवभदीः पितरं मोतमातरं मानः प्रियास्तनोरुद्ररीरिखः मानस्तोकेतनये मान आयुषिमानो गोकुमानो अश्वयुखरीकः मानववीरानुद्रपामिनो वधीरेः क्वन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्यदिशाञ्च पतये नमो नमो हरिकेशेभ्यः पशूनां पतये नमो नमः शक्पिञ्जराय तिखीमते पथीनां पतये नमो नमो हरिकेशाय पवितिनुष्ठानां पतये नमः नमो बभ्लुसाय व्याधिने नानां पतये नमो नमो भविष्य हेत्यजगदां पतये नमो नमो रुद्रादनाक्षत्राणां पतये नमो नमः सूताय हन्त्यबनानां पतये नमः नमो रोहितास्तपते वृक्षणां पतये नमो नमो भुवन्ते बार्कृताविकृतीनां पतये नमो नमो मन्त्रिणे वाणिज्याख्याणां पतये नमो नमो चुर्गोखाय क्रन्दति पितॄणां पतये नमः नमः कृष्णाय तया धावते सुतरां पतये नमो नमः सहमानानि व्याधिन आव्याधिन्यां पतये नमो नमो निखिङ्गणिककुवास्थेनानां पतये नमो नमो निचरयुपरिचराय रणजानां पतये नमः नमो भञ्जते परिभञ्जते स्थायनां पतये नमो नमो निखङ्गेण युक्तिमतिस्कृणां पतये नमो नमः श्रीकाभ्यो जिगाग्गुसद्भ्योष्ठां पतये नमो नमो श्रीमद्भ्यनक्तं तर्द्भिकृन्तानां पतये नमः नम उष्णिघिणिगिरिजराकुलञ्चालं पतये नमो नम इखुमद्विदन्वाभ्यश्च वो नमो नम आतुनानेभ्यः प्रतिददानेभ्यश्च वो नमो नम आचिद्भ्यश्च वो नमः नमो विसृजभ्य वो नमो नमः स्वपद्विजाग्रभ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठभ्याभ्यश्च नमः नमः सभाभ्यः सभापतिभ्यश्च वो नमो मनुष्येभ्यो स्वपतिभ्यश्च वो नमो नमः आव्याद्रिभ्यो विवेद्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रगुहतिभ्यश्च वो नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृच्छेभ्यो गृच्छपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो अर्थभ्यर्थेभ्यश्च वो नमो नमः क्षत्रेभ्यः संग्रहितृभ्यश्च वो नमो नमो मह्भ्यो अर्भकेभ्यश्च वो नमः नामस्तक्षव्रतकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखालेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वनिभ्यो मृगेभ्यश्च वो नमः नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय रुद्राय च नमः सर्पाय च पशुपते च नमो नीलग्रीवाय च सिंहराज नमः कपर्देन च उत्तेकेशाय च नमः सहस्राक्षाय च हस्तधर्माय च नमः गिरिशाय च किपिष्टाय च नमो मीडुष्टमाय च खुमते च ॐ नमो रस्वाय च वामनाय च नमः बृहते च बर्हीयसे च नमो वृद्धाय च हृदय च नमः ग्राय च प्रथमाय च नमः आचौचाधिराय च नमः शीघ्र्याय च शिव्याय च नमो उर्म्याय च शन्याय च नमो नाड्याय च लिप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः शोभ्याय च प्रतिसर्जाय च नमो जाम्याय च खेम्याय च नमः श्लोक्याय च वसन्याय च नमः उर्भ्रजाय च खल्याय च ॐ नमो भन्याय च क्षाय च नमः स्रवाय च प्रतिस्रवाय च नमः आशुखिणाय च श्रुताय च नमः शूराय च वभ्यने च ॐ नमो बिल्बिने च कवचिने च नमः भरण च बरूथिने च नमः श्रुताय च श्रुतसेनाय च नमः दुन्द्भ्याय च नन्याय च ॐ नमो दृष्टवे च प्रमुखाय च नमः खिङ्गिणे च खुदिमते च नमः तीक्ष्णे क्षौचायुधिने च नमः स्वायुधाय सुधुने च नमः श्रुत्याय च पथ्याय च नमः काट्याय जल्प्याय च नमः कुल्याय च सर्याय च नमो नाड्याय च वसुन्धाय च नमः कुप्याय च वट्याय च नमः विग्र्याय तृप्याय च मेध्याय च द्विचाय च वृक्षाय च ॐ नमो वात्याय च रेक्ष्म्याय च नमः वास्तव्याय च वासुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च रुणाय च ॐ नमः संगवे च पशुपतये च मुग्राय च भीमाय च नमः ग्रेवधाय च दूरेवधाय च नमः हन्त्रे च अनीयसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमः ताराय ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शूद्राय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्राय च नमः तीर्थाय शुक्ल्याय च नमः सर्प्याय च फेन्याय च ॐ नमः चिकित्साय च प्रवाज्याय च नमः किग्गुशीलाय च खेणाय च नमः कपर्देन च पुलस्थाय च नमः इर्णियाय च पृथ्याय च ॐ नमो वृज्याय च गोष्ठ्याय च नमः तल्प्याय च गेह्याय च नमो वृद्ध्याय च ऋप्याय च नमः काट्याय च गवरिष्ठाय च ॐ नमः सुक्याय च ऋत्याय च नमः पाग्गुसुव्याय च रजिचाय च नमो लोप्याय च लोप्याय च नमो उर्व्याय च सूर्याय च ॐ नमः पर्णाय च पर्णसदाय च नमः गुर्मणाय च विघ्नते च नमः आखिरते च प्रखिरते च नमः ईखुकृद्भ्यो धनुकृभ्यश्च वो नमो नमो वः किरिकेभ्यो देवानागूर्देभ्यो नमो विचन्केभ्यो नमो विक्षिणकेभ्यो नमः आनिहृतेभ्यः। ओम द्रापे अंधस्पते दरिद्रनीललोहित आशां प्रजानां मेखां पशूनां माभ्येर्मारोमोचनाय किंचन ममत इमा रुद्राय तवसे कप्रदिने क्षगीराय प्रभरामयमतिः यथा समसद्युपदे चतुपदे विश्वं पुष्टं ग्राम्यस्मिन् जाते रुद्रश्वातनु हूँ शिवा विश्वाहा बेखजे शिवार्तश बेखजे तया नम्रणजीवसे परिणोरुद्रचे हेतिर्वृङ्क्तु प्रतिखचे दुर्मदृगायोः अवथिराम गवद्व्यस्तनुखमिडवथुकायतनायमृडं मीजुष्टम शिवतम शिवना शुभना भवं परमे वृक्ष आचरपिना विवृतागहि विकीर्द्र विलोहित नमस्ते भगवः दास्य सहस्रगुहेतयन्यमस्मिन्निबुधाः सहस्राणि सहस्रशो बाह्वोस्तव हितयः तासामिशन भगवपराचिनां खाकृते असङ्ख्यातः सहस्राणि जिरुद्रा अधिभिमाम तिखागुहस्रयोजने वदनान्तन्मसि अस्मिन् महत्यरणन्तरिक्षे भवादि तिखागुहस्रयोजने वदनान्तन्मसि नीलग्रीवाः श्रीकण्ठादिवग्गोरुद्रापिधृताः तिखागुहस्रयोजने वदनान्तन्मसि नीलग्रीवाः श्रीकण्ठाः सर्व अदाक्षमातराः तिखागुहस्रयोजने वदन्वान्तन्मसि जय वृक्षकुशक्तिं जरा नीलग्रीवा विलोहिताः तेखागुहस्रयोजने वदन्वान्तन्महे ये भूतानामधिपतये विशिकासः कपर्दिनः तेखागुहस्रयोजने वदन्वान्तन्महे ये पथां पथिरक्षय ऐलवृदा आर्जुतः तेखागुहस्रयोजने वदन्वान्तन्महे ये तीर्थानि प्रचरन्ति श्रीकास्थानि खिङ्गिणः तेखागुहस्रयोजने वदन्वान्तन्महे येन्येखु विवेदिन्ति पात्रे जनान्न तेखागुहस्रयोजने वदन्वान्तन्महे ज एतान्तस्य भूयागुहस्र दिशो रुद्राभ्ये तेखागुहस्रयोजने वदन्वान्तन्महे नमोस्तुद्रेभ्यो जैरिविजिखां परिखं श्वः तेभ्यो दश प्राचीर्दश दक्षादश प्रतीचीर्दशो नीचीर्दशुर्वाः तेभ्यो नमोऽस्तु तेनो वन्तु तेनो मृडयन्तु ते जनकजश्चनुद्वेष्टितमेखाञ्जम्बिद्मः नमोस्तुद्रेभ्यो जयन्तरक्षजिखां पाथिकवः तेभ्यो दश प्राचीर्दश दक्षादश प्रतीचीर्दशो नीचीर्दशुर्वाः तेभ्यो नमोऽस्तु तेनो वन्तु तेनो मृडयन्तु ते जनकजश्चनुद्वेष्टितमेखाञ्जम्बिद्मः नमोस्तुद्रेभ्यो जे पृथिव्यां जे खामन्नमिखवः तेभ्यो दश प्राचीर्दश दक्षादश प्रतीचीर्दशो नीचीर्दशुर्वाः तेभ्यो नमोऽस्तु तेनो वन्तु तेनो मृडयन्तु ते जनिखोजश्चनुद्वेष्टितमेखाञ्जम्बिद्मः। हरिः ओम। ओम वयगु सोम भरते तव मनस्तनुखुबिभृतः प्रजावन्तः सचेमहि एकतिरुद्रभागः सहस्रताम्बिकया तञ्जुखुस्वाहा एकतिरुद्रभागाकृते पशुः अवरुद्रमदिमह्यवदेवं त्र्यम्बकं यथानुवश्य संस्कर यथान श्रेय संस्कर यथानुव्यवसायत बेखजमसि बेखजङ्ग विश्वाय पुरुषाय बेखजम सुखं मेखाय मेख्ये त्र्यम्बकं जजामयि सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योरुं त्र्यम्बकं जामयि सुगन्धिं पतिवेदनम् उर्वारुकमिज्ञानितो मुख्यमामुतः एतत्ते रुद्रावसन्ति न परमूजवतोतिः अवततधर्मापिनाकावसः कृत्तिवासाय गुसन्न शिवोतिः त्रायुखं जमदग्नेः कश्यपस्य त्रायुखं दब्देवे खुत्रायुखं तन्नो अस्तु त्रायुखं शिवो नामासि स्वदितिथे पिता नमस्ते अस्तु मामाहिगुषिः निवर्तयाम्याखिन्नाद्याय प्रजननाय रायस्पोखाय प्रजास्ताय सूर्याय नतं विलासज इमा जजानान्यदुःख्वाकमन्तरं बभूव निहारेण प्रावृता जल्प्या च सूत्रे पक्थोसा सचरन्ति विश्वकर्मा ह्यजनिष्ठदेव आदिगन्धर्वो अभवद्वितीयः तृतीयः पिता जनितौ खदीनामपां गर्भं व्यदधात् पुरुत्रा। हरिः ओम। उग्रश्च भीमश्च द्वान्तश्च दुर्निच सा सौवां च अभिवाच विक्षिपा स्वाहा अग्निगुरुदेनाशिनिगुरुदया पशुपत्नीं कृष्णरेदेन भवञ्जगन्धां सर्वमसाभ्यामीशानमनुना महादेवमन्तः परशविनग्रं देवं बनिष्ठुना बष्ट्यन शङ्गिनिकुशाभ्यम् उग्रलोहितेन मित्रगुसौवृत्तेन द्रन्दौ वृत्तेनेन्द्रं प्रक्रीडेन मूर्तो बलेन दाद्याब्रूदां भवश्यकण्ठगुरुदृशान्तः पार्श्वं महादेवस्य चक्रच्छर्पस्य बलुषुः पशुपते पुरिदं लोमभ्य स्वाहा लोभ्य स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा मेलुभ्यः स्वाहा माघुसेभ्यः स्वाहा स्नाभ्यः स्वाहा तभ्यः स्वाहा मज्जभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा बियासाय स्वाहुव्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्तमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा दिखकृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेखजाय स्वाहा जमाय स्वाहा अंतकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्याय स्वाहा विश्वेभ्यो देवेभ्य स्वाहा द्यावा पृथिव्याग् स्वाहा। हरिः ओम। भूर्भुवः स्वः भाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे दीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जगदिन्द्रकल्पनाम प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च मे आधीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे नक्षश्च मे बलं च मे जगदिन्द्रकल्पनाम ओजश्च मे सहश्च मे आत्मा च मे तनु च मे शर्म च मे भर्म च मे गानि च मे स्थीनि च मे परुगुखे च मे शरीराणि च मे आयुष मे जरा च मे जगदिन्द्रकल्पनाम। ज्येष्ठ्यञ्च म आधिपत्यञ्च मे मन्युच मे वामच मे मश्च मे वश्च मे जयमा च मे महिमा च मे भरिमा च मे प्रतिमा च मे बरिखमा च मे द्रागिमा च मे वृद्ध्यं च मे वृद्धिश्च मे तृप्त्यं कल्पन्तां सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महच्च मे क्रीडा च मे मूढ च मे जात्यं च मे जनिख्यमानं च मे सूक्तं च मे सुकृतं च मे जद्यं कल्पन्तां ऋतं च मृतं च मे क्षमं च मे नाम च मे जीवातुश्च मे दीर्घातुं च मे नरित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाच्च मे सुलीनं च मे जद्यं कल्पन्तां जनता च मे धृता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महच्च मे संविच्च मे ज्ञात्रं च मे सुश्च मे परुश्च मे क्षीरं च मे लश्च मे जद्यं कल्पन्तां सञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनश्च मे भगश्च मे द्रोणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे जश्च मे जद्यं कल्पन्तां ऊर्च मे सून्द्रेता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे शक्ति च मे सपीति च मे कृति च मे वृष्टि च मे जयत्रं च मे औद्विद्यं च मे जद्यं कल्पन्तां रैश्च मे राश्च मे पुष्टं च मे पुष्टि च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयं च मे क्षितं च मे नं च मे क्षुश्च मे जद्यं कल्पन्तां वित्तं च मे वेद्यं च मे भूतं च मे भविष्यं च मे सुखं च मे सुपत्यं च मे वृद्धं च मे वृद्धिश्च मे क्लप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे जद्यं कल्पन्तां व्रीहश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे उद्गाश्च मे खल्वाश्च मे प्रियङ्गाश्च मे णवश्च मे श्यामकाश्च मे निवारश्च मे गोधूमाश्च मे मसूराश्च मे जद्यं कल्पन्तां अस्माच्च मे वृत्तिकाश्च मे गिर्यश्च मे पर्वताश्च मे चिकिताश्च मे वनस्पतश्च मे हिरण्यं च मे यश मे श्यामं च मे लोहं च मे शीशं च मे त्रपु च मे जद्यं कल्पन्तां अग्निश्च मे आपश्च मे वीरुदश्च मे औषधश्च मे कृष्टपच्च मे कृष्टपच्च मे ग्राम्यश्च मे पथव आरण्यश्च मे वित्तं च मे वित्तं च मे भूतं च मे भूतिश्च मे जद्यं कल्पन्तां वाचो च मे वाचोति च मे कर्म च मे शक्ति च मे अर्थ च मे एम च मित्या च मे गति च मे जद्यं कल्पन्तां अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पति च मे इन्द्रश्च मे जद्यं कल्पन्तां मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे तुष्टा च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जद्यं कल्पन्तां पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे समाश्च मे इन्द्रश्च मे नक्षत्राणि च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे जद्यं कल्पन्तां अग्गुश्च मे रश्मिश्च मे अभ्यश्च मे दीपश्च मे अग्गुश्च मे इन्द्रजामश्च मे इन्द्रवायश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जद्यं कल्पन्तां आग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे इन्द्राग्निश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे केवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्नीवतश्च मे हार्यो जनश्च मे जद्यं कल्पन्तां श्रुचश्च मे चमसाश्च मे भाव्यानि च मे द्रोणकलशश्च मे ग्रावाणि च मे दिखणि च मे पूतभृच्च मे आधवनि च मे वेदिश्च मे बरिश्च मे वभृच्च मे सुखाकारश्च मे जद्यं कल्पन्तां अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे त्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे गुलयः चक्वरयोरिश्च मे जद्यं कल्पन्तां व्रतं च म ऋतवश्च मे तपश्च मे संवत्सरश्च मे होरात्र उर्वष्टि मे बृहद्रथन्तरे च मे जद्यं कल्पन्तां एका च मे तिस्रश्च मे तिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च म एकादश च म एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश मे पञ्चदश मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविंशतिः च म एकविंशतिः च मे त्रयोविंशतिः मे त्रयोविंशतिः च मे पञ्चविंशतिः मे पञ्चविंशतिः मे सप्तविंशतिः मे सप्तविंशतिः मे नवविंशतिः मे नवविंशतिः च म एकत्रिंशत् मे एकत्रिंशत् मे त्रयत्रिंशत् मे जद्यं कल्पन्तां चतुर्थमिष्टौ च मे इष्टौ च मे द्वादश मे द्वादश मे षोडश मे षोडश मे विंशतिः मे विंशतिः मे चतुर्विंशतिः मे चतुर्विंशतिः मे अष्टाविंशतिः मे अष्टाविंशतिः मे द्वात्रिंशतिः मे द्वात्रिंशतिः मे षट्त्रिंशतिः मे षट्त्रिंशतिः मे चत्वारिंशतिः चत्वारिंशतिः मे चतुश्चत्वारिंशतिः मे चतुश्चत्वारिंशतिः मे अष्टाचत्वारिंशतिः मे जद्यं कल्पन्तां त्रैवी च मे त्रैवी च मे नित्यवाट् च मे नित्यवहि च मे पञ्चावि च मे पञ्चावि च मे त्रिवत्सच्च मे त्रिवत्सा च मे तुर्जवाट् च मे तुर्जवहि च मे जद्यं कल्पन्तां पष्टवाट् च मे पष्टवहि च म उक्षा च मे बसा च म रेखावच्च मे बृहच्च मे नौडांश्च मे धेनुश्च मे जद्यं कल्पन्तां भाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा कर्तवे स्वाहा बसवे स्वाहा हर्पतये स्वाहा हिन्मुग्धाय स्वाहा मुग्धाय वैनग्गुसिनाय स्वाहा विनग्गुसिनान्त्यायनाय स्वाहा अन्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहा अधिपतये स्वाहा प्रजापतये स्वाहा इयन्ते राजन्त्राय जनता मन ऊर्जे त्वा वृष्टे त्वा प्रधानान्त्वा अधिपत्याय आयुर्जग्देन कल्पतां प्राण जग्देन कल्पतां चक्षुर्जग्देन कल्पतां श्रोत्रं जग्देन कल्पतां वाग्जग्देन कल्पतां मनोजग्देन कल्पतां आत्मा जग्देन कल्पतां ब्रह्मा जग्देन कल्पतां ज्योतिर्जग्देन कल्पतां स्वर्जग्देन कल्पतां पृष्ठं जग्देन कल्पतां जग्दो जग्देन कल्पतां स्तोमश्च जुजुच्च रिक्च सामच बृहच्च रथन्तरञ्च स्वर्देवा अग्रमामृता अभूम प्रजापतेः प्रजा अभूम विश्वाः। हरिः ओम भूर्भुवः स्वः ऋचं वाचं प्रपद्ये मनो जुजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये भागोजः सहोजो मय प्राणापानौ जन्मे छिद्रं चक्षुः मनुसुभातृतृण्णं बृहस्पतिः तद्ददातु छन्दो भवतु भुवनस्य पतिः भूर्भुवः स्वः। गायत्री मंत्र। ॐ कयान सत्र आभुवदूति सदा वृदः सखा कया सचिष्ठयावृता कत्वा सत्यो मदानामग्गोष्ठो मत्सदन्दसः दृढाचिदारुजे वसु अभिखुणः सखिनामविता जरित्रिणं सतं भवाचूतिभिः कया त्वन्न उति अभिपरमण्डसे बृखन्द कया स्तोत्रभ्य आभर इन्द्रो विश्वस्य तन्नो अस्तु निपदे सञ्चतुपदे तन्नो मित्रः संवरुणः सन्नो भवत्रजमा छन्द इन्द्रो बृहस्पतिः सन्नो विष्णुर्क्रमः सन्नो पातः पवताग्गुसन्नस्तपुथसूर्जः सन्नः कनिकर्तदेवः पर्जन्यो अभिवर्षतु अहानि सम्भवन्तु नः सद्गुरात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामोऽपि शन्न इन्द्रा वरुणा सन्न इन्द्रा पुघ्ना भाजसातौ समिन्द्रा सोमा सुता सञ्जोः तन्नो देवीरभिष्टय आपो भवन्तु पितये सञ्जोरभिस्रवन्तु नः शोधा पृथिविनो भवान् निवेशने जच्छानः सर्वस्मृताः आपो इष्ठामयो भूषान ऊर्जे ददातन महैरणचक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उशतेरिमात्रः तस्मा अरङ्गमामो जशिक्षया जिनुतः आपो जनथाचनः द्यौः शान्तिरन्तरिक्षगु शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिब्रह्म शान्तिः सर्वगु शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेति द्रैते दृग्गुहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तम् मित्रस्य चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे द्रैते दृग्गुहमा जोक्ते सन्दृशिव्यासं जोक्ते सन्दृशिव्यासं नमस्ते हरसे शोचिखे नमस्ते अस्त्वचिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावकोऽस्मभ्यग्गु शिव भव नमस्ते अस्तु विद्युते नमस्ते स्तनयत्नवे नमस्ते भगवन्नस्तु जतः स्वः समीहसे जतो यतः समीहसे ततो नो अभयं कुरु षण्णः कुरु प्रयाभ्यो भयन्नः पशुभ्यः सुमित्र्या न आपोखद सन्तु दुर्मित्र्यास्तस्मै सन्तु जोष्पां द्वेष्टि जञ्जपनिभः चक्षुर्देवतं पुरताच्चुकर्मचरतः पश्येम शरदः शतं जीवेम शरदः शतं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमरीनाः श्याम शरदः शतं भूयश्च शरदः सदातः। हरिः ॐ स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्ददातु। ॐ पयः पृथिव्यां पय ओषधीषु दिव्यन्तरिक्षे पयोदाः पयस्वतीः प्रदिशः सन्तु मह्यम्। ॐ विष्णोर्राटमसि विष्णोः दप्तरेस्तो विष्णोः शूरस्य विष्णोर्ध्रुवसि वैष्णवमसि विष्णवे त्वा अग्निर्देवता भातो देवता सूर्यो देवता चन्द्रमा देवता बसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भो स्वां भवोद्भवाय नमः। वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः बलविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो सघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्रूपेभ्यः। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवमस्तु सदाशिवम्। ॐ शिवो नामासि स्वधितिष्ठे पिता नमस्ते अस्तु मामायुगुषिः निवर्तयाम्याय प्रजननाय राय पोखाय सुप्रजास्वाय सूर्याय। ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव। ॐ द्यौः शान्तिरन्तरिक्षगु शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि शान्तिः ॐ सर्वेखां वा एखा वेदानाग्गोरासो जत्साम सर्वेखामेवैनमेतद्वेदानाग्गो रसेनाभिषिञ्चति। शान्तिः शान्तिः शान्तिर्भवतु सुशान्तिर्भवतु सर्वारिष्ट सर्वोपद्रव शान्तिरस्तु। बाणरावणचण्डै च शृङ्गी भृङ्गिरिटादय सदाशिवप्रसादेन सर्वे गृह्णन्तु साम्भवाः।